नमस्कार मित्राणि शुभसन्ध्या। कान्ट्राक्ट् हैस्कूल् टीचर् विंशति द्वाविंशतिनिमित्तं ये सिद्धतां कुर्वन्ति तेषां कृते एव वयम् अद्य किञ्चित् इतोपि संस्कृतभाषामनोविज्ञान पुनश्च संस्कृतशिक्षणपद्धतीनां सम्पर्के पुनश्च मूल्याङ्कनसन्दर्भे अपि चर्चां कुर्मः। सम्प्रति प्रारम्भं कुर्मः एव। तादृशाः केचन प्रश्नाः सन्ति येषां सम्पर्के सम्प्रति वयं प्रारम्भं कुर्मः एव। पूर्वमपि इतोपि प्रश्नपत्रत्रयस्य अपि व्यवस्थां कृतवन्तः। तत्सर्वम् अपि उपरि ऐ बटन् मध्ये तस्य लिङ्क् वर्तते, पुनश्च डिस्क्रिप्शन् मध्ये प्लेलिस्ट् अस्ति, तत्र गत्वा भवन्तः भागं ग्रहीतुम् अर्हन्ति। विगतप्रश्नपत्रे अहमेकं तत्र व्यस्तताकारणात् एकं शीघ्रातिशीघ्रकथनकारणात् एकम् अशुद्धताम् उपयुक्तवान्। व्यापकं वाचनम् इति अधलिखितेषु केन सह सम्बन्धः नास्ति। अहं सम्बन्धः अस्ति इति विचिन्त्य उक्तवान्, किन्तु अत्र नेगेटिव् अस्ति। व्यापकवाचनम् अधलिखितेषु केन सह सम्बन्धितः नास्ति। सम्यक् उत्तरं भवति एतत् पाठस्य सामान्य अवबोधनार्थम् अस्ति। एतदत्र सम्यक् उत्तरं भवति। अहं कदाचित् व्यस्तताकारणात् अहं द्वितीयविकल्पमेव उक्तवान्। व्यापकं वाचनं कुर्मः चेत् किमर्थं भवति व्यापकं वाचनम्? एतेन अधिकम् आनन्दः लभ्यते, सत्यमस्ति एव। प्रत्येकप्रश्नस्य अर्थमपि जानीमः। सूक्ष्मविषयाणां पठनं भवति, येन गम्भीरबोधः अपि भवति, पुनश्च एतेन भाषाधिगमस्य अपि वृद्धिः भवति। अतः सम्यक् उत्तरं चतुर्थविकल्पे वर्तते। अस्तु, इदानीम् अद्यतनप्रश्नपत्रस्य आरम्भं कुर्मः एव। ये केपि पश्यन्ति ते अधोभागे स्वस्य उत्तराणि अपि लिखन्तु, अन्तिमसमये अपि स्थापयन्तु कियत् अङ्कान् अपि प्राप्तवन्तः। पुनश्च व्यापकपठनात् एव अस्ति, व्यापकं पठनं छात्राणां रुचिं वर्धयति। एतद् कस्य नियमानुसारम् अस्ति? अपरिचितानां शब्दानाम् अर्थस्य अनुमानकरणे, पाठे आगतेषु व्याकरणविषयेषु ध्यानार्थं, कवितासम्पाठे, आनन्दार्थं पाठस्य पठने। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। व्यापकपाठनं छात्राणां रुचिं वर्धयति। किमर्थं रुचिं वर्धयति इत्युक्ते आनन्दार्थं पाठस्य पठने भवति। सम्यक् विकल्पः अत्र आनन्दार्थं पाठस्य पठनं प्रचलति। यदा व्यापकरूपेण वयं पठामः, गम्भीररूपेण तमेव विषयं पठामः, तदा अस्माकं तमेव विषयं पठितुम् इतोपि आनन्दः आगच्छति। अतः सम्यक् उत्तरम् अत्र चतुर्थविकल्पः भवति। अपरिचितानां शब्दस्य अनुमानकरणम् अपि नाम अनुमानं तदा एव कुर्मः यदा आनन्दार्थं पठामः। यदा विषयस्य अवबोधनं भवति सम्यक्तया, तदापि अपरिचितशब्दानामपि अर्थं स्वयमेव आगच्छति, यदा पठने अस्माकम् इच्छा आगच्छति। पाठे आगतेषु व्याकरणविषयेषु अपि तत्रैव वयं ज्ञातुं पारयामः। अतः अयं विकल्पः अपि अत्रैव संश्लिष्टः अस्ति। कवितासम्पाठः अपि अत्रैव संश्लिष्टः भवति। यत्र आनन्दः आगच्छति तत्र उत्तरं स्वयमेव आगच्छति, तत्र शब्दस्य अर्थं स्वयमेव आगच्छति। परवर्ती प्रश्नं पश्यामः। आगमनविधेये सोपानानि सन्ति। अत्यन्तसरलः प्रश्नः अस्ति। आगमनविधेये कानि कानि सोपानानि सन्ति? आगमनविधेः प्रयोगः भवति व्याकरणशिक्षणे। तत्र उदाहरण, प्रस्तावना, निरीक्षणं, नियमनिर्धारणम्, एतत् चत्वारः भवति एव आगमनविधिः। आगमनविधिः अन्ये एकमपि नाम अस्ति यद् भवति आरोहविधिः। आरोहविधिः अपि आगमनविधेः अन्यम् अपरम् एकं नामं वर्तते एव। आगमनविधेः सोपानानां विषये यदि चर्चां कुर्मः चेत् तत्र भवति प्रारम्भिकसमये आगच्छति प्रस्तावना इत्युक्ते उदाहरणं, पुनश्च आगच्छति उदाहरणं, तदुपरान्त उदाहरणस्य निरीक्षणं, नियमनिर्धारणं, मूल्याङ्कनम्, एतद् भवति आगमनविधेः एव सोपानानि। अतः सम्यक् विकल्पं यदि अत्र पश्यामः चेत् अत्र प्रथमविकल्पः एव सम्यक् भवति। उदाहरणं, प्रस्तावना, निरीक्षणं, नियमनिर्धारणम्। आगमनपद्धतिः अथवा आरोहपद्धतिसम्पर्के अहं स्वतन्त्रं वीडियो निर्मितवान्। उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, गत्वा द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति। शिक्षकः लेह इत्यस्य उपरि एकस्य पाठस्य आरम्भं करोति। आरम्भात् पूर्वं सः अधो निर्दिष्टं चित्रं कृष्णफलके लिखित्वा चर्चाम् आरभते। एवं प्रकारेण एकं चित्रं करोति, लेह इति स्थापयति, पुनश्च खाद्यसंस्कृतिश्च, भाषाः, वातावरणं, पुनश्च प्रसिद्धस्थानानि, एवं प्रकारेण चित्रे मध्ये स्थापयति। नाम एतादृशं चिन्तनं नाम किम्? अत्र सम्यक् भवति पश्यन्तु। खाद्यसंस्कृतिविषये बोधयति, कुत्रचित् भाषाविषये, एवं प्रकारेण स्थापयति। वातावरणं विषये अत्र वदति, प्रसिद्धस्थानानां विषये वदति। लेह इत्युक्ते लद्दाख् इति स्थानस्य एकं स्थानं वर्तते, लेह एव। कृष्णफलके शिक्षकेन विरचितम् एतत् चित्रम् अस्ति। राज्यमानचित्रं, संकल्पनात्मकं मानचित्रं, संकल्पनामानचित्रं, विषयकमानचित्रं, मानचित्रणयन्त्रं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। नाम कृष्णफलके चित्रितम् एतादृशं चित्रम् अथवा एतादृशं मानचित्रं कस्य मानचित्रस्य अंशः अस्ति इति पश्यामः चेत् तत्र सम्यक् उत्तरं भवति संकल्पनात्मकं मानचित्रम् इति। परवर्ती प्रश्नं प्रति पश्यामः एव। व्याकरणपाठयोजनाय क्रमं वर्तते।
व्याकरणं जानीमः व्याकरणपाठयोजना व्याकरणपाठयोजनायाः क्रमः कः अस्ति प्रस्तुतिकरणं सामान्यीकरणं नियमीकरणं नियमीकरणं सामान्यीकरणं प्रस्तुतिकरणं सामान्यीकरणं नियमीकरणं प्रस्तुतिकरणं प्रस्तुतिकरणं नियमीकरणं सामान्यीकरणम् अत्र सम्यक् विकल्पं यदि पश्यामः चेत् अत्र समुचितं विकल्पं भवति एव प्रस्तुतिकरणं सामान्यीकरणं नियमीकरणम् आरोहपद्धत्या अनुगुणम् अस्ति यत्र द्वितीय तृतीय विकल्पं न भवति यतोहि प्रस्तुतिकरणम् अन्ते अस्ति अत्रापि किमस्ति प्रस्तुतिकरणं तु प्रारम्भिकसमये अस्ति चतुर्थे किन्तु नियमनिर्धारणं तृतीयस्थाने नास्ति अतः एतदपि न भवति अतः सम्यक् विकल्पः प्रारम्भिकसमये प्रस्तुतिकरणीयम् इत्युक्ते उदाहरण इत्यादिकानि स्थापनीयानि अनन्तरं तत्र पुनश्च सामान्यीकरणम् अपि करणीयं परवर्तिकाले नियमस्यपि निर्धारणम् अपि करणीयमेव इत्युक्ते सूत्रस्य व्याख्यानम् इत्यादिकं करणीयं परवर्ति प्रश्नं पश्यन्तु प्रभाविरूपेण बालाः लेखनस्य अधिगमनं करिष्यन्ति यदा लेख्यं छात्राः शिक्षकात् आज्ञापयेन स्वीकुर्वन्ति लेख्यं छात्राणां सन्दर्भानुकूलं सार्थकं च भवति शिक्षकस्य सन्दर्भानुकूलं संस्कृतिपरकं च लेख्यं भवति कथितध्वनेः लिखितरूपस्य सम्बन्धः लेख्ये अस्ति समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव प्रभाविरूपेण बालाः लेखनस्य अधिगमनं करिष्यन्ति यदा अत्र सम्यक् विकल्पं भवति लेख्यं छात्राणां सन्दर्भ अनुकूलं सार्थकं च यदि भवति इत्युक्ते कथनस्य अभिप्राये यदि लेखः छात्रानुकूलः अस्ति इत्युक्ते एतद् छात्रानुकूलं छात्रकेन्द्रितम् अस्ति प्रारम्भिकं पश्यन्तु लेख्यं छात्रा शिक्षकस्य आज्ञापयेन कुर्वन्ति अत्र शिक्षकस्य अधिकारं भवति पुनश्च तृतीयविकल्पे अपि समानरूपेण अस्ति शिक्षकस्य सन्दर्भानुकूलम् इत्युक्ते अत्रापि शिक्षकस्य भूमिका भवति कथितध्वनेः लिखितरूपस्य सम्बन्धः लेख्ये अस्ति इत्युक्ते एतत् कथितध्वनेः लिखितरूपम् इत्युक्ते एतदपि कस्यचित् आदेशेन चलति अतः सम्यक् विकल्पं यदि पश्यामः चेत् द्वितीयविकल्पः भवति लेखं यदि अथवा लेखः यदि छात्राणां सन्दर्भानुकूलम् अस्ति चेत् तेन बहु लाभः भवति एव परवर्ती बिन्दुं पश्यामः कवितापाठयोजनायां न भवति इत्युक्ते अत्र उल्लिखितः अस्ति कवितापाठयोजनायां न भवति पाठप्रबन्धनं काठिन्यनिवारणं साक्षात् अनुवादः सौन्दर्य अनुभूतिप्रश्नाः पश्यामः चेत् अत्र समुचितविकल्पः भवति पाठ्यप्रबन्धनम् इति पाठ्यप्रबन्धनं तु आवश्यकं भवति तथापि एते च तिस्रा विकल्प अपेक्षया त्रयाणां विकल्पानाम् अपेक्षया एतत् किञ्चित् अधिकं पाठप्रबन्धनस्य आवश्यकता न भवति अतः सम्यक् विकल्पः प्रथमं स्वीकर्तुम् अर्हामः एव अधोलिखितेषु किं परिमाण उपागमस्य प्रतिफलं नास्ति एतद् अत्यन्तं शिक्षककेन्द्रितम् अस्ति पश्यन्तु यदा कदापि किमपि शिक्षककेन्द्रितम् इति वदति चेत् तद् विकल्पः कदापि न भविष्यति अतः शिक्षा सर्वदा छात्रकेन्द्रितः स्यात् अतः प्रथमः विकल्पः अशुद्धमेव एतद् व्यवहारवाद्यु उपागम आधारितम् अस्ति एतद् किमस्ति व्यवहारवाद आधारितम् अस्ति वा एतस्य लक्ष्यम् अन्तिमप्रस्तुति उपरि अस्ति पुनश्च एतद् लक्ष्यं विचाराणाम् उत्पत्तिः अस्ति मित्राणि पश्यामः चेत् अत्र समुचितविकल्पं भवति चतुर्थविकल्पः एतद् लक्ष्यं विचाराणाम् उत्पत्तिः अस्ति एव नाम परिणाम उपागमस्य प्रतिफलं किं नास्ति इत्युक्ते एतद् विचाराणाम् उत्पत्तिः नास्ति एव असत्यकथनं वर्तते श्रवणकौशलस्य अभावे भाषणकौशलस्य विकासः नैव भवितुं शक्यते शुद्ध उच्चारणं भाषणकौशलस्य विकासः करणीयः वाचनेषु प्रथमम् आदर्शवाचनं पुनः अस्ति अन्तिमं च अनुवाचनम् अस्ति अनुवाचनम् अध्यापकनेतृत्वे भवति अपि तु अनुकरणवाचनं छात्राणां नेतृत्वे भवति सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव एतस्य असत्यकथनं किम् अस्ति इत्युक्ते एतेषु चतुर्षु कः किम् अशुद्धं वर्तते पश्यामः चेत् अत्र सम्यक् विकल्पः भवति तृतीयविकल्पः एव यतोहि वाचनेषु प्रथमम् आदर्शवाचनं प्रचलति सत्यमेव किन्तु अन्तिमम् अनुवाचनम् एतद् असत्यं भवति यतोहि अन्तिमे किं भवति कदाचित् मौनवाचनं भवति अतः सम्यक् विकल्पः अत्र असत्यं भवति एतदेव श्रवणकौशलस्य यदि अभावः भवति भाषणकौशलस्य विकासः नैव सम्भवति तथैव शुद्ध उच्चारणार्थं भाषणकौशलस्य विकासः तु करणीयः एव विकल्पद्वयं सत्यं वर्तते अनुवाचनं यदा भवति तदा शिक्षकः तत्र मुख्यभूमिकां स्वीकरोति किन्तु अनुकरणवाचनं यदा भवति तदा छात्राः वदन्ति छात्राणाम् अनुकरणं कृत्वा अन्ये छात्राः भवन्ति अतः असत्यकथनं भवति वाचनेषु प्रथमम् आदर्शवाचनम् अस्ति अन्ते अनुवाचनम् इति परवर्ती प्रश्नः अस्ति प्रक्रिया उपागमानुसारं निम्नलिखितेषु कस्य उपयोगः लेखनकार्यस्य आरम्भकाले शिक्षकेन न क्रियते इत्युक्ते सिम्पल् रूपेण नाम सामान्यरूपेण अवगच्छन्तु लेखनकार्ये प्रारम्भिकसमये कस्य उपयोगः न भवति इति विचारमन्थनं
पुनश्च अस्ति टिप्पणीलेखनं, प्रारूपलेखनं, संशोधनं। पश्यामः अत्र किञ्चित् एकवारम् अवलोकनं कुर्वन्तु एव। प्रारम्भिकसमये पश्यन्तु विचारमन्थनं लेखनस्य प्रारम्भिकं कार्यं भवति एव विचारमन्थनं। यदि चिन्तनं न आगच्छति मनसि, चिन्तनस्य यदि किञ्चित् मन्थनं न कुर्मः तर्हि सम्यक् रूपेण कदापि लेखितुं न पारयामः। अतः प्रथमविकल्पः सत्यम् अस्ति एव, सम्यक् अस्ति एव। एतत्तु शिक्षकः करोति एव, न क्रियते इति पृच्छति, अतः करोति एतत् कार्यं। पुनश्च अस्ति टिप्पणीलेखनं। टिप्पणीलेखनं कदा भवति? यदा सारांशलेखनं कुर्मः, यथा परीक्षायाः पूर्वदिवसे। इदानीम् एकमेकं बिन्दुं भवन्तः स्थापयन्ति। तपद श्रवणकौशलं किं नाम श्रवणकौशलविषये पञ्चबिन्दवः स्थापयन्ति, भाषणकौशलविषये पञ्चबिन्दवः स्थापयन्ति। एतदस्ति एव टिप्पणीलेखनं। प्रारूपलेखनं किं किं लेखनीयं तदतु लेखनकार्यमेव किं किं लेखनीयं, प्रबन्ध लिखन्ति तत्र किं किं लेखनीयम्, उपक्रमः, सारकथा, उपकारिता, एतत् भवति ड्राफ्टिङ्ग्, एतत्तु आवश्यकं भवति। संशोधनम् अपि आवश्यकं भवति। प्रारम्भिकसमये ते कार्यत्रयं चलति, किन्तु टिप्पणीलेखनम् अन्तिमे चलति। अतः सम्यक् विकल्पः अत्र भवति टिप्पणीलेखनम् इति। टिप्पणीलेखनम् अन्तिमकार्ये चलति एव। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नं पश्यामः। सत्यकथनं वर्तते। एतेषु चतुर्षु किं सत्यं कथनं वर्तते? प्रारम्भिकलिखित अधिगमविषयस्य भवति भाषणम्, अन्तिमकौशलं मननं, लेखनकौशलस्य विकासाय जक्टौट् विधि आवश्यकी अस्ति, मौनवाचनम् अस्ति, सस्वरवाचनम्। अत्यन्तसरलः प्रश्नः एव अस्ति, उत्तरमपि प्रायः जानन्ति इति चिन्तयामि। सम्यक् विकल्पः अत्र भवति लेखनकौशलस्य विकासः जक्टौट् विधि प्रचलति इति। यदि प्रारम्भिकलक्षित अधिगमविषयस्य भाषणं नास्ति, श्रवणं वर्तते, अतः एतत् अशुद्धं भवति। अन्तिमं कौशलमस्ति अस्माकं मननं नास्ति, अन्तिमं कौशलं भवति लेखनं। मौनवाचनमस्ति, मौनेन पठनम् एव, मुख न उद्घाटनं कृत्वा पठनम्। अतः एतदपि सस्वरं नास्ति एव, सस्वरं वाचने स्वरेण स पठनीयम् इति। अतः सम्यक् विकल्पः तृतीयविकल्पः भवति अत्र लेखनकौशलस्य विकासाय जक्टौट् विधि। प्रश्नं पश्यन्तु। पात्र अभिनयम् इत्युक्ते रोल् प्ले प्रत्येकभाषाकक्षया अभिन्न अङ्गरूपेण स्यात्, यतः मुक्तरूपेण छात्राः गल्पकरणे समर्थाः भविष्यन्ति, अथवा एतत् कक्षायाः प्रबन्धने प्रभावी साधनम् अस्ति, अथवा एतेन छात्राः कथां कण्ठस्थीकर्तुं समर्थाः भवन्ति, एतेन छात्राः सार्थकभाषा अभिव्यक्त्युः समर्थाः भवन्ति। सम्यक् उत्तरं यदि पश्यामः चेत् अत्र समुचितं विकल्पं भवति चतुर्थविकल्पः एव। एतेन छात्राः भाषा अभिव्यक्त्युः समर्थाः भवन्ति। रोल् प्ले कुर्मः, अभिनयं कुर्मः, नाटकं कुर्मः। अहमपि दिनद्वयात् पूर्वं विद्यालये एकं नाम नाटकस्य अभ्यासं कारितवान्, मातृभक्ते चाणक्य इति। तत्र छात्राः स्वस्य भावं स्वस्य शैल्या अपि उपस्थापयन्ति, येन तेषां भाषा अधिगम, भाषा अभिव्यक्तिः अपि बहु सुदृढतया भवति। इतोपि अन्यान् पश्यन्तु। छात्राः मुक्तरूपेण गल्पकरणे समर्थाः भविष्यन्ति। गल्पकरणम् इत्युक्ते वार्तालापं करणीयम्, अस्माकं लक्ष्यं नास्ति कक्षासु कदापि, अशुद्धमस्ति। प्रबन्धने प्रभावी साधनमस्ति। कक्षायाः प्रबन्धनार्थम् एतत् कदाचित् सहायकसामग्री भवितुम् अर्हति, किन्तु भाषा कक्षामध्ये नाम अभिन्न अङ्गं किमस्ति? छात्राः स्व अभिव्यक्तिं प्रकटयितुं शक्नुवन्ति एव। चतुर्थविकल्पः नास्ति चेत् द्वितीयविकल्पः सम्यक् भवति। छात्राः कण्ठस्थीकर्तुं समर्थाः भवन्ति। कण्ठस्थीकरणमपि अस्माकं लक्ष्यं नास्ति, अतः सम्यक् विकल्पः अत्र चतुर्थ एव भवति। परवर्ती प्रश्नः अस्ति। ज्ञानस्य दृढीकरणाय प्रश्नाः भवन्ति। ज्ञानस्य दृढीकरणनिमित्तं कीदृशाः प्रश्नाः आगच्छन्ति? प्रस्तावनप्रश्नाः, अन्वेषणात्मकप्रश्नाः, श्यामपट्टप्रश्नाः, प्रभाकौशलप्रश्नाः। अत्र समीचीनं विकल्पं भवति। पश्यामः चेत् अत्र अन्वेषणप्रधानप्रश्नः एव अत्र सम्यक् भवति। यतो प्रस्तावनप्रश्नः पूर्वज्ञानेन सह सम्बन्धितः भवति। श्यामपट्टप्रश्नः श्यामपट्ट इत्युक्ते विषयेन सह सम्पर्कितः भवति, किन्तु ज्ञानस्य दृढीकरणार्थम् अन्वेषणप्रधानप्रश्नः एव समीचीनं भवति एव। परवर्ती प्रश्नं पश्यन्तु। प्रदत्तविषयम् आधारीकृत्य छात्राय एकां यदा लघुकवितां रचयितुं निर्देशयति, तदा सः सज्जनात्मकचिन्तनं करोति, इत्युक्ते क्रियेटिव् थिङ्किङ्ग् आनयति, समान अनुभूतिचिन्तनम् आनयति, सहानुभूतिकं चिन्तनम् आनयति, सांस्कृतिकचिन्तनम् आनयति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। इत्युक्ते नाम एकं विषयम् आधारीकृत्य छात्राय यदा एकं लघुकवितां रचयितुं दद्मः, इत्युक्ते चिलिका इति विषयं समादृत्य चिलिकासन्दर्भे एकं लेखां लिखितुं वयं वदामः चेत्
तदा छात्र किं करोति सम्यक् विकल्पं यदि अत्र पश्यामः चेत् क्रियेटिव् थिङ्किङ्ग् सः आनयति सृजनात्मकचिन्तनं सः करोति एव कथं रचना करणीया किं किं तत्र स्थापनीयम् एतेषु विषयेषु थिङ्किङ्ग् प्रारम्भं करोति सर्जनात् इत्युक्ते सज्जना इत्युक्ते अवगच्छन्तु एव रचनात्मककौशलस्य विकासं भवति एव अतः सम्यक् विकल्पः प्रथमः एव अत्र समुचितविकल्पः भवति एव परवर्ती प्रश्नं पश्यन्तु उद्देश्य कथनं घटकं वर्तते उद्देश्य कथनं कस्य एकं घटकम् इत्युक्ते पाठ अस्ति एव उद्देश्य कथनं कस्य एकं पाठ अस्ति अत्र सम्यक् विकल्प चत्वारविकल्पाः सन्ति एव प्रस्तावना श्यामपट्टप्रश्नानाम् अन्वेषणप्रधानप्रश्नानां प्रवाहकौशलानां सम्यक् विकल्पं यदि पश्यामः चेत् तत्र सम्यक् विकल्पः भवति हर्वटीय पञ्चपद्धतिं पश्यन्तु अन्यथा यत्र कुत्रापि पश्यन्तु सर्वत्र एतदेव उल्लिखितं भवति प्रस्तावनायाम् एव उद्देश्ये कथनम् इत्युक्ते उपस्थापनम् उपक्रमः इति उच्यते अपि खलु उपक्रमः अपि इत्यपि उच्यते एव अतः तत्रैव उद्देश्ये कथनम् अस्माकं भवति एव केषुचित् स्थानेषु एतद् अतः सम्यक् प्रस्तावनम् इति भवति परवर्ती प्रश्नं पश्यामः प्रश्न वर्तते छात्रान् उत्कृष्टपाठकान् कर्तुं शब्दकोशीयविकासः महत्त्वपूर्णघटकम् अस्ति तदर्थम् अधोलिखितेषु किं प्रभावकारी पद्धतिः भवति इत्युक्ते किञ्चित् प्रश्नम् अवगच्छन्तु छात्र उत्कृष्टपाठकान् कर्तुं छात्रम् उत्तमरूपेण एकं पाठकं कर्तुं वयं किं कुर्मः छात्राणां शब्दकोशीयविकासं कुर्मः शब्दकोशीय डिक्शनरी पवर् वर्धयामः तदर्थम् अधोलिखितेषु डिक्शनरी इत्यस्य सहायतानिमित्तं किं सम्यक् विकल्पः भवति समानार्थीनां विपरीतार्थकानां च शब्दानां विस्तृतां शब्दराशिं छात्राः कंठस्थीकुर्युः कंठस्थीकरणं कदापि सम्यक् नास्ति अतः समुचितविकल्पः अत्र एतत् कदापि भवितुं नार्हति कंठस्थीकरणं लक्ष्यमेव नास्ति अस्माकं यदा यदा छात्राः नवीनशब्दं पश्यन्ति तदा ते शब्दकोशस्य अवलोकनं कुर्वन्ति इत्युक्ते अत्र कथनस्य अभिप्रायः भवति वारं वारम् एकस्य सहायता नेतव्या एतदपि सम्यक् न भवति एव द्वितीयविकल्पः अपि सम्यक् न भवति यतोहि एतद् वारं वारं शब्दकोशस्य वारं वारम् अवलोकनं करणीयं वारं वारं सहायता नेतव्या एतदपि सम्यक् विकल्पः न भवति एव परवर्ती प्रश्नं पश्यन्तु विकल्पं पश्यन्तु छात्राः पाठे कठिनशब्दान् रेखाङ्कितान् कुर्युः तेषां वाक्योपयोगिता कुर्युः यदि कठिनशब्दान् अवगच्छन्ति रेखाङ्कनं कुर्वन्ति पुनश्च वाक्योपयोगं कथं करिष्यन्ति यदा तस्य अर्थं न जानन्ति अतः एतदपि न भवति एव अतः अन्तिमविकल्पं पश्यन्तु नवशब्दस्य अर्थानुमानं कर्तुं छात्राः सन्दर्भस्य उपयोगं कर्तुं प्रयासं कुर्युः नवशब्दस्य अर्थ अनुमानं कर्तुं नूतनशब्दस्य अर्थस्य अनुमानं कर्तुं छात्राः सन्दर्भस्य उपयोगं कर्तुं शक्यते इत्युक्ते तस्य अर्थम् अवगन्तुं कदाचित् सन्दर्भे इत्युक्ते शब्दकोशस्य उपयोगं कर्तुं शक्यते कदाचित् कर्तुं शक्यते सर्वदा इति न वदति अत्र नवशब्दस्य अर्थ अनुमानं कर्तुं छात्राः सन्दर्भस्य उपयोगं कर्तुं प्रयासं कुर्युः एव भवतु परवर्ती प्रश्नं पश्यामः षोडशप्रश्नः अस्ति वेदानां मुखत्वेन स्वीक्रियते वेदस्य मुखं किम् अस्ति इति अत्यन्तसरलः प्रश्नः एव अस्ति व्याकरणं छन्दः अनुवादः यज्ञः चत्वारविकल्पाः सन्ति किन्तु एतेषु सम्यक् विकल्पः समुचितविकल्पः भवति व्याकरणम् इति वेदानां मुख्यत्वेन स्वीकृतम् अस्ति व्याकरणं परवर्ती प्रश्नः अस्ति बालस्य जीवनविषये महत्त्वपूर्णघटनानां विषये शिक्षकः अवलोकनं करोति तेषाम् उपरि वर्णात्मकम् अभिलेखनं च करोति किं तत् कथ्यते अनुष्ठानशास्त्रं सञ्चयनी अवलोकनं पुनश्च उपख्यानात्मकम् अभिलेखनं सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव बालस्य जीवनस्य विषये महत्त्वपूर्णघटनानां विषये शिक्षकः अवलोकनं करोति तेषाम् उपरि वर्णात्मकम् इत्युक्ते लिखित्वा स्थापयति अभिलेखनं च करोति तद् किं कथ्यते अनुष्ठानशास्त्रम् इत्युक्ते मौखिकं कार्यं नास्ति तद् लिखितं चलति एव पुनश्च सञ्चयिनी इति अस्ति तदुपरान्त एव अवलोकनम् इति अस्ति पुनश्च उपख्यानात्मकम् अभिलेखनम् एवं प्रकारेण चत्वारि विकल्पाः सन्ति समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव यदि पश्यामः चेत् अत्र सम्यक् विकल्पः भवति उपख्यानात्मकम् अभिलेखनम् इत्युक्ते अनुष्ठानशास्त्रं तु नास्ति एव कदापि न सम्भवति एव छात्रम् बालस्य जीवनस्य विषये एकं वयं लिखामः खलु तस्य जीवनवृत्तान्तं लिखामः यथा डैरी मध्ये लिखामः तथैव लिखामः उपख्यानात्मक अभिलेखनं तदेव उच्यते परवर्ती प्रश्नं पश्यामः दृश्यसाधनेषु परम्परागतसाधनं वर्तते अत्र सम्यक् उत्तरं बहु सरलः प्रश्नः अस्ति सम्यक् उत्तरं भवति श्यामपट्टः इति परवर्ती प्रश्नः अस्ति पश्यन्तु अधोलिखितेषु किं सफलसम्भाषणगतिविधेः लक्षणं स्यात् बालानां सहभागविषमता सगतिविधिः येन बालानां कृते वार्तालापं कर्तुम् अवसरः दीयते केवलं लक्ष्यभाषाणां वार्तालापं कर्तुं छात्रेभ्यः अवसरः दीयते
कक्षायां प्रबन्धने प्रभावं स्थापयितुं ध्यानाकर्षणशीलछात्रेभ्यः अधिकं वार्तालापं कर्तुम् अनुमतिः दीयते। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र वदति अधोलिखितेषु किं सफलसम्भाषणगतिविधेः लक्षणं स्यात्, लक्षणम् अस्ति इति पृच्छति एव। अत्र प्रश्नमेकवारं सम्यक् रूपेण अवगच्छन्तु। अत्र प्रश्नं करोति यत् किं नाम सफलं सम्भाषणम् इत्युक्ते उभयोः वार्तालापं चलति, एतद् एकवारम् अवगच्छन्तु एव। सफलसम्भाषणगतिविधिः किम् अस्ति इति नाम कथनस्य अभिप्रायः एवम् अस्ति यत् सफलसम्भाषणं कदा भविष्यति, यदा उभयोः वार्तालापः चलिष्यति। बालानां सहभागे विषमता भवति चेत् कदापि न सम्भवति। समता भवति चेत् सम्यक् भवति, विषमता भवति चेत् उभयोः मध्ये युद्धवत् भवति, अतः एतत् सम्यक् न भवति। सा गतिविधिः येन बालानां कृते वार्तालापं कर्तुम् अवसरः दीयते, सा एव गतिविधिः येन बालानां कृते वार्तालापं कर्तुम् अवसरः दीयते, उभयोः मध्ये वार्तालापं चलति, नाम अनेन सफलसम्भाषणं भवति एव। यथा वयं संस्कृतभारतीय सम्भाषणवर्गेषु पश्यामः, सम्भाषणाय अपि सर्वदा सर्वत्र प्रकोष्ठे अपि सम्भाषणं संस्कृतेन भवतु इति तत्र लक्ष्यं भवति। परवर्ती अस्ति केवलं लक्ष्यभाषाणां वार्तालापं कर्तुं छात्रेभ्यः अवसरः दीयते। लक्ष्यभाषणम् इत्युक्ते केवलम् एकामेव भाषां वदामः, तेन वार्तालापं कर्तुं छात्राणां कृते यदि अवसरं दद्मः तेनापि लाभः न भवति एव, अतः एतदपि विकल्पः शुद्धं भवति। कक्षायाः प्रबन्धने प्रभावं स्थापयितुं ध्यान आकर्षणीयशीलछात्रेभ्यः अधिकं वार्तालापं कर्तुम् अनुमतिः दीयते। केवलं केचन छात्राणां कृते एव ध्यानाकर्षणे इत्युक्ते उत्तमछात्राणां कृते एव केवलं व्यवस्थां कुर्मः वा न, अनेनापि छात्राणां लाभः नास्ति, अतः अयं विकल्पः अपि अशुद्धं भवति। सम्यक् विकल्पः अत्र द्वितीयविकल्पः एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकं नास्ति, गृहकार्ये सुविधाजनकं, स्मरणे सहायकं, भाषाशिक्षणे साध्यं, शिक्षणे अवलम्बनम्। चत्वारः विकल्पाः सन्ति एव। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। पाठ्यपुस्तकं नास्ति एव। एतेषु चतुर्षु विकल्पेषु किं पाठ्यपुस्तकस्य आवश्यकता नास्ति एव। अत्र सम्यक् विकल्पं यदि पश्यामः चेत् किञ्चित् डिफिकल्ट् युक्तं प्रश्नम् अस्ति एव, अतः अत्र सम्यक् उत्तरं भवति भाषाशिक्षणे साध्यं भवति। यतो हि गृहकार्यं सुविधाजनकं भवति, सत्यम् अस्ति एव, यतोहि एतस्य उपयोगं कुर्मः चेत् गृहकार्यं सरलतया भवति एव। पुनश्च स्मरणे सहायकं भवति, छात्राः यत् किमपि विषयं यदि स्मरणे स्थापयन्ति तदर्थमपि रटनप्रक्रियानिमित्तमपि पाठ्यपुस्तकस्य आवश्यकता भवति। शिक्षणस्य अभिलम्बनम् अर्थात् शिक्षादानक्षेत्रे तु पाठ्यपुस्तकं नित्यन्तम् आवश्यकम् अस्ति, अतः एतदपि आवश्यकं भवति। किन्तु भाषाशिक्षणे इत्युक्ते भाषा यथा वदामि शिक्षणम् अस्ति, अधिग्रहणम् अस्ति, यथा केरलप्रदेशं गच्छामः तत्र मलयालं भाषां नाम यदि ज्ञातुम् इच्छामः तदर्थं पाठ्यपुस्तकस्य आवश्यकता एव नास्ति, अतः सम्यक् विकल्पः अत्र पाठ्यपुस्तकस्य आवश्यकता नास्ति, कुत्र भाषाशिक्षणस्य साध्यरूपेण एव। परवर्ती प्रश्नः अस्ति वायोगोस्की महोदयस्य मतानुसारं भाषायाः अधिगमार्थं सर्वतो महत्त्वपूर्णघटकं किम्? वायोगोस्की महोदयं तु जानीमः, सः तु सामाजिकभावविनिमयविषये वदति, अतः वायोगोस्की महोदयानुसारं भाषायाः अधिगमार्थं सर्वतो महत्त्वपूर्णघटकं भवति सामाजिकभावविनिमयः इति। पाठ्यपुस्तकं वेतार्यन्तं शब्दकोश एते न भवन्ति, तस्य उल्लेखः भवति भाषाशिक्षणार्थं, भाषा अधिग्रहणार्थम्, अधिगमार्थं कस्य आवश्यकम् अस्ति? अधिक सामाजिकभावविनिमयस्य एव आवश्यकम् एव भवति एव। परवर्ती प्रश्नः अस्ति एव मूल्याङ्कनं वर्तते। द्वाविंशतिः प्रश्नः अस्ति मूल्याङ्कनं वर्तते। व्यापकनिरीक्षणं, सततनिरीक्षणं, परीक्षणेन सह परिष्करणं, सर्वे विकल्पाः। अत्र यदि पश्यामः चेत् सम्यक् विकल्पः भवति, मूल्याङ्कनं भवति, सर्वेपि विकल्पाः अत्र सम्यक् भवति। व्यापकनिरीक्षणं भवति, सततनिरीक्षणं भवति, परीक्षणेन सह परिष्करणम् अपि भवति। तत् सम्यक् विकल्पः अत्र यदि पश्यामः चेत् चतुर्थविकल्पः एव अत्र सम्यक् विकल्पः भवति एव, यतोहि एते सर्वे एव मूल्याङ्कने एव अन्तर्भुक्ताः एव भवन्ति। तथैव परवर्ती प्रश्नं पश्यामः सम्भाषणकौशलस्य अभ्यासार्थम् अधोलिखितेषु किं सर्वाधिकम् उपकारकं भवति? कस्यचित् विषयस्य उपरि छात्रे एका लघवी औपचारिकप्रस्तुतिः करणीया, अथवा शिक्षकछात्रेभ्यः एकम् उद्देश्यमूलकं श्रुतलेखं दद्यात्। प्रदत्तानां सङ्केतानाम् आधारेण छात्राः कथायाः स्वबुद्ध्या स्वशब्दैः उपस्थापनं कुर्युः। छात्रे एकस्याः परियोजनायाः उत्तमम् अभिलेखनस्य प्रस्तुतिकार्याः एव। समुचितं विकल्पं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र उल्लिखितः अस्ति सम्भाषणकौशलस्य अभ्यासार्थम् अधोलिखितेषु किं सर्वाधिकम् उपकारकं भवति एव। पश्यामः चेत् अत्र तृतीयविकल्पः एव भवति। प्रदत्तानां सङ्केतानाम् आधारेण छात्राः कथायाः स्वबुद्ध्या स्वशब्दैः उपस्थापनं कुर्वन्ति। नाम प्रश्नम् एकवारं पुनश्च अवगच्छन्तु। सम्भाषणकौशलस्य अभ्यासार्थम्
अधोलिखितेषु किम् उपकारकं भवति? अत्र सम्यक् विकल्पः भवति तृतीयविकल्पः एव। प्रदत्तानां सङ्केतानाम् आधारेण छात्राः कथायाः स्वबुद्ध्या स्वशब्दैः एव उपस्थापनं कुर्वन्ति इति। सम्यक् विकल्पः तृतीयविकल्पः एव अत्र सम्यक् भवति एव। परवर्ती बिन्दुः अस्ति शिक्षणे अधिगमसाधनानां प्रयोगे उद्देश्यं नास्ति। शिक्षणे अधिगमसाधनानां प्रयोगे उद्देश्यं नास्ति। रुचिवर्धनं, ज्ञानस्य परिपुष्टता, सक्रियता, ज्ञानस्य अस्थायीकरणं। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षणे अधिगमसाधनरूपेण प्रयोगे नास्ति इति पृच्छति एव। अधिगमसाधनस्य प्रयोगे रुचिवर्धनं छात्राणां करणीयं, ज्ञानस्य परिपुष्टता करणीयम् अस्ति, सक्रियता भी करणीयम् अस्ति, किन्तु ज्ञानस्य अस्थायीकरणं कदापि न करणीयम्। अतः सम्यक् विकल्पः अत्र चतुर्थविकल्पः एव भवति एव। तथैव परवर्ती प्रश्नं पश्यामः। पठनस्य का अवस्था छात्राणां पूर्वज्ञानेन सह नवीनज्ञान आधारीगृहीतस्य ज्ञानस्य तथा च कक्षया बहिर्जगतेन सह सम्बन्धस्थापने सहायतां करोति? पूर्वपठनं, मध्ये पठनं, पठनात् पूर्वं पठनं, पाठे पठनं। चतुर्णां पठनानां विषये अत्र उल्लिखितः भवति एव। अत्र प्रश्नं करोति पठनस्य का अवस्था छात्राणां पूर्वज्ञानेन सह नवीन अधिगृहीतस्य ज्ञानस्य तथा च कक्षया बहिर्जगतस्य च सम्बन्धं स्थापयति? सम्यक् उत्तरं भवति अत्र पारे पठनम् इत्युक्ते पोस्ट रीडिंग इत्युक्ते परवर्ती पठनम् एव। किं भवति इत्युक्ते यत् पठितवन्तः शिक्षकः अत्र प्रश्नम् एकवारम् अवगच्छन्तु सरलतया। नाम कीदृशं पठनं विषयं स्थायीरूपेण अस्माकं मनसि स्थापयति। अत्र किं भवति यदि कक्षायां किं भवति शिक्षकः पाठयति, पाठनात् परं यदि एकवारं तमेव विषयं वयं पठामः तदा एव विषयः चिरस्थायी भवति। पुनश्च बहिर्जगतेन सह किञ्चित् सम्बन्धः अपि स्थापयति। नाम तादृशं पठनं किम् उच्यते? नाम परपठनम् इत्युक्ते पोस्ट रीडिंग इत्युक्ते शिक्षकस्य पाठनात् परम् एव पठनं भवति। पूर्वपठनं पाठनात् पूर्वं यदि पठामः चेत् कष्टशब्दानाम् अर्थं ज्ञातुं न पारेम, अतः सम्यक् न भवति। मध्ये पठनं शिक्षकः पाठयति, मध्ये वयं पठामः, अत्रापि समस्या भवति, गडबडि भविष्यति। पठनात् पूर्वं शिक्षकस्य पठनात् पूर्वं वयं पठामः तथैव पूर्वपठनमेव अस्ति, अतः एतदपि न भवति। सम्यक् विकल्पः परपठनम् इत्युक्ते शिक्षकस्य पाठनात् परं यदि पठामः तत्र शिक्षकः उदाहरणानि वदति, बहिर्जगतेन सह अपि अस्माकं सम्बन्धः भवितुम् अर्हति एव। परवर्ती प्रश्नः अस्ति प्रश्नपत्राणाम् उद्देश्यं वर्तते अभिव्यक्तिग्रहणं, सर्वे विकल्पाः, संस्कृतिज्ञानं। सम्यक् विकल्पं यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति तृतीयविकल्पः। सर्वे विकल्पाः सन्ति। अभिव्यक्तेः विकासः भवतु, ग्रहणं भवतु, विषयग्रहणं भवतु, संस्कृतिज्ञानम् अपि भवतु। सम्यक् विकल्पः अत्र भवति तृतीयविकल्पः एव, सर्वे विकल्पाः इति। परवर्ती प्रश्नः अस्ति ज्ञानवादी सिद्धान्तानुसारं बालाः अधिगमनं प्रभावीरूपेण कुर्वन्ति यदा कक्षा शिक्षकस्य नियन्त्रणे स्यात् तथा च सः छात्रः छात्राणां कृते अधिकम् अवकाशं न ददाति। एकवारं प्रश्नम् अवगच्छन्तु एव। ज्ञानवादी सिद्धान्तानुसारं बालाः अधिगमनं प्रभावीरूपेण भवन्ति, एतत् सर्वं त्यजन्तु एव। अधिगमनं कुत्र भवति? यदा शिक्षकस्य नियन्त्रणे एव कक्षा भवति, पुनश्च छात्राणां कृते अधिक अवकाशः नास्ति, एतत्तु भवति शिक्षककेन्द्रितकक्षा, एतत्तु कदापि न समीचीनमस्ति। व्याकरणनियमान् कण्ठस्थीकर्तुं छात्रान् प्रोत्साहनं दद्मः, कण्ठस्थीकरणमपि अस्माकं लक्ष्यं नास्ति, अतः एतदपि न भवति। कृष्णफलकात् छात्राः स्पष्टतया उत्तराणि लिखन्ति, एतदपि किम् अभवत् एव पुस्तककेन्द्रित अथवा अभवत् एव, यत् तत्र उल्लिखितं तस्यैव अवलोकनं करोति, अतः एतदपि न भवति। विभिन्नकौशलाधारितकार्येषु गतिविधिषु च सहभागं ग्रहीतुं शिक्षकः छात्रान् प्रोत्साहयति। सम्यक् विकल्पः एतदेव भवति, यतोहि अधिगमार्थं शिक्षकः किं करोति, भिन्नभिन्नगतिविधिः भवति, भिन्नभिन्नकार्यक्रमः भवति, तदर्थं सः छात्रान् वदति, तत्रापि सहभाग्यताम् अपि ग्रहीतुमपि सः दर्शयति एव, प्रोत्साहं प्रदानं करोति एव। अतः चतुर्थविकल्पः एव सम्यक् भवति एव। परवर्ती प्रश्नः अस्ति मौखिकपरीक्षायाः भेदः वर्तते निबन्धात्मकपरीक्षा, वस्तुनिष्ठपरीक्षा, शलाकापरीक्षा, अन्वयलेखनं। समुचितं विकल्पम् अत्र पश्यामः चेत् अत्र समुचितविकल्पं भवति शलाकापरीक्षा इति। शलाकापरीक्षा एव मौखिकपरीक्षायाः अंशः वर्तते। साक्षात्कार, शलाकापरीक्षा एतत् सर्वं भवति मौखिकपरीक्षायाः अंशविशेषः एव। परीक्षणं द्विविधम् अस्ति खलु, मौखिकपरीक्षां, लिखितपरीक्षणं। लिखितपरीक्षाम् अपि द्विविधम् अस्ति, निबन्धात्मकं पुनश्च वस्तुनिष्ठ। वस्तुनिष्ठपरीक्षायाः मूल्याङ्कनं सततं योग्यं भवति, सर्वत्र ग्रहणीयम् अपि भवति, किन्तु निबन्धात्मकमध्ये किं भवति तद् ग्रहणं न भवति, किन्तु तत्र छात्रस्य अभिव्यक्तेः कौशलस्य विकासं वयं ज्ञातुं पारयामः एव।
परवर्ती प्रश्नं पश्यन्तु एव। उत्तमश्रोता कः अस्ति? अत्र पृच्छति उत्तमश्रोता कः अस्ति? कथं शब्दस्य कथनं भवति इति ज्ञातुं शक्नोति। कथं भावनायाः उपयोगः भवति इति अभिज्ञातुं शक्नोति। पृष्ठस्य प्रश्नस्य उचितां प्रतिक्रियां दातुं शक्नोति। प्रत्येकशब्दस्य समुचितम् उच्चारणं कर्तुं शक्नोति। समुचितं विकल्पं ये जानाति वक्तुम् अर्हन्ति एव। पश्यामः चेत् तत्र समुचितविकल्पं भवति पृष्ठस्य प्रश्नस्य उचितं प्रतिक्रियां दातुं शक्नोति। उत्तमश्रोता सः एव वर्तते यः नाम विषयं श्रवणं करोति, श्रवणात् परं किम् अस्ति अस्माकम् उत्तरं दातव्यं। पृष्ठस्य प्रश्नस्य उचितं प्रतिक्रियां यदा दातुं शक्नोति तदा एव सः अथवा सः एव उत्तमश्रोता भवति एव। सम्यक् विकल्पः अत्र तृतीयविकल्पे भवति। पृष्ठस्य प्रश्नस्य उचितां प्रतिक्रियां दातुं शक्नोति स एव उत्तमश्रोता भवति। परवर्ती अथवा अन्तिमं प्रश्नं प्रति गच्छामः। लेखनशैल्या परीक्षणं कै प्रश्नाः भवति? लेखनदृष्ट्या इत्युक्ते लेखनकार्यमत्र प्रचलति। परीक्षणं कै प्रश्नाः भवति? वस्तुनिष्ठ, सत्यासत्यप्रश्न, मेलकस्थापनं, निबन्धात्मकप्रश्नः। सम्यक् विकल्पः लेखनाय अस्ति, अतः सम्यक् विकल्पः निबन्धात्मकप्रश्नः इति भवति एव। यतो एते त्रयः पूर्वनिर्धारिताः सन्ति, अतः सम्यक् विकल्पः चतुर्थ एव भवति। मित्राणि एते एव केचन अद्यतनप्रश्नाः आसन्, येषां सम्पर्के वयं चर्चां कृतवन्तः। मिलामः आगामिसत्रे, तत्र इतोपि आलोचनां कुर्मः प्रश्नानां सम्पर्के, यतो परीक्षा बहु सन्निकटे अस्ति। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।